भीमरूपी महारुद्रा वज्रहनुमान मारुती वनारे अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठवि बले सौख्यकारे शोकहर्ता धूत वैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचले बाहो आवेशे लोटला पुरे कालाग्नि कार देखता कापति भये ब्रह्माण्डे माईली नेणो आवळे दन्तपङ्कति नेत्राग्निलिल्या ज्वाला भुपुटी ताटिल्या वळे पुच्चते मुर्डिले माथा तिरिटी कुंदले वरी सुवर्णकटिका कटिका सोटी धंडा किंखिनिलांगला ठकारे पर्वता ऐसा तका सरपातलू जबलांग पाहता मोठे महाविद्धुल्लते परी पोटिचा कोटि उड्डाणे जे पावे उत्तरे कडे मन्दा सारिखा द्रोणु क्रोधे उत्पाटिला बले आणिला नेला आला मनोगति मनासे टाकिले मागे गति सी तु अनुपासोनि ब्रह्माण्डा होत जातसे तया सी तुळणा कोठे मेरुमन्दा रधा ब्रह्माण्डा भोमते वेढे भज्रपुच्छ तयासि पूर्णा कैचि ब्रह्माण्डे पाहता न से आरक्तदेखिले डोळाग्रासिले सूर्यमण्डला वाडता वाढता वाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्र पौत्र समस्त पावते रूप विद्यादि स्तोत्र करोनिया भूतप्रेत सम्बन्धादि रोगव्याधि समस्त नासति तूतते चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले बले दृढदेवो निःसन्देवो गुणे रामदासे अग्रकर्णु कपिकुलासि मण्डणू रामरूपे अन्तरात्मा दर्शने दोष नासति भीमरूपी महारुद्रा वज्रहनुमान मारुते नारी अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठी बले सौख्यकारे शोकहर्ता दूत वैष्णव गायका दीनानाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवंता पुण्यशीला पावना परितोषका ध्वजाङ्गे ऊचलि बाहो आवेशे लोटलापुरे कालाग्नि देखता कापति भये ब्रह्माण्डे मायिली नेणु आवळे दन्तपङ्कति नेत्राग्निवाला भुपुटी ताजिल्या ता बले पुच्छते मुरडिले माथा किरीटि कुण्डले वरी सुवर्णकटिका सोटी घण्टा किङ्किनिलाङ्गला ठकारे पर्वता ऐसा नेटका सडपातळु पाहता मोठे महाविद्युल्लते परि कोटिचा कोटि उड्डाणे झे पावे उत्तरे कडे मन्दाद्री सारिखा द्रोणु क्रोधे उत्पाटिला बले आणिला मागुटी आला गेला मनोगती मनासि टाकिले मागे गतिसी तुळणानसे अनुपासोनि ब्रह्माण्डा कोठे सी धाकुटे ब्रह्माण्डा भोमते वेढे तयासी तु कैचि ब्रह्माण्डि पाहता नसे आरक्तदे डोळाग्रा सूर्यमण्डला ढका वाढे भेदिले शून्यमण्डला धन धान्य पशुवृद्धि पुत्रपौत्र समस्तै पावति रूप विद्यादि स्तोत्रपाठे करोण्या भूतप्रेत सम्बन्धादि रोगव्याधि समस्तै नासति टति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले दृढदेवो निस्सन्देहो संख्याचन्द्रकला गुणे रामदासी अग्रवर्णु कपिकुलासि मण्डणु रामरूपी अन्तरात्मा दर्शने दोषना सती भीमरूपी महारुद्रा वज्रहनुमान मारुति वनारि अञ्जनी सूता रामदूता प्रभञ्जना महाबली प्राणदाता सकला ऊठवि बले सौख्यकारी शोकहर्ता धूर्त वैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे कोचली बावो आवेशे लोटला पुरे कालाग्नि कालरुद्राग्नि देखता कापति भये ब्रह्माण्डे मायली नेणो आवले दन्तपङ्कि नेत्राग्नि मुरडिले माता किरटि कुण्डले बलि सुवर्णकटिका सोटी घण्टा किं किला ठकारे पर्वता ऐसा नेतका सडपातलु चपलाङ्गपाहता मोठे महाविद्युल्लते परि कोटि चा कोटि उद्दाणे झे पावे उत्तरे कडे मन्दात्रि सारिखा द्रोणु क्रोधे उत्पाटिला बळे आणिला मागुति नेला आला गेला मनोगति मनासि टाकिले मागे गति सि तुलनानसे अणुपासो निब्रह्माण्डा एव ढावोत जातसे तयासे तोरणा पठे मेरुमन्दारधाकुटे ब्रह्मांडाभोवते वेढे वज्रपुच्छे करुषके तयासे तोरणा कैची ब्रह्मांडी पाहता नसे आरक्त देखिले डोळा ग्रासिले सूर्यमण्डला ढता बाढता बाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपौत्र समस्तै पावति रूप विद्यादिस्तोत्रपाठे करोण्या भूतप्रेत सम्बन्धादिरोगव्याधि समस्तै नासति ूटति चिन्ता आनन्दे दर्शने हे धरा पनरा श्लोके लाभे शोभले भले दृढदेवो निस्सन्देवो संख्याचन्द्रकला गुणे रामदासी अग्रगरुणु कपिकुलासिमण्डणू रामरूपी अन्तरात्मा दर्शने दोषना सती इति श्रीरामदासकृतसङ्कटनिरसनं मारुतिस्तोत्रं सम्पूर्णम्